कारणता सन्दर्भे सुपरिचिताः जाताः इति। इयं कारणता आधुनिकैः वैज्ञानिकैः अपि स्वीक्रियते। कारणतां विना किमपि कार्यं वैज्ञानिकम् आधुनिकं यत्किमपि भवति तदपि न साधयितुं शक्यते। अतः कारणतायाः यच्चिन्तनं प्राचीनम् अस्ति तस्य प्राचीनस्य न्यायशास्त्रसम्बद्धस्य चिन्तनस्य उपयोगः प्रयोगः आधुनिकैः वैज्ञानिकैः अपि प्रयोगशालायां कस्यापि तत्त्वस्य आविष्करणकाले नूनं कार्यः इति विनिवेद्य अहं स्वकीयं वक्तव्यं कारणतां पुरस्कृत्य अत्रैव अवसाययामि। धन्यवादाः। नमस्कारः।